अथ द्वितीयोऽध्यायः। हरि ओम्। सोमः पुनानो अर्षति सहस्रधारो अत्यवि वायोरिन्द्रस्य निष्कृतं पवमानमवस्य वो विप्रमभिप्रगायता सुष्वाणन्देववीतये पवन्ते वाजसातये सोमा सहस्रपाजसः गृणाना देववीतये उतनो वाजसातये पवस्व बृहतीरिषाः द्युमदिन्दो सुवीर्यं तेन सहस्रिणो रयिं पवन्तामा सुवीर्यं सुवाना देवास इन्दवः अत्याहियानान् हेतृभिरसृग्रं वाजसातये विवारमव्यमाशवाः वाष्णा अर्षन्तीन्दवो बिभत्सन्नदेनवा दधन्वीरे गभस्त्योः जुष्ट इन्द्राय मत्सरः पवमानकनिक्रदत विश्वा अपद्विषो जहि अपघ्नन्तो अरावणः पवमानः स्वदृशाः यो नावृतस्य सीदता परिप्रासीषदत्कविः सिन्धोरुर्मावधिश्रिता कारं बिभ्रत्पुरुस्पृहं गिरा यदि सबन्धवः पञ्चव्राता अपस्यवाः परिष्कृण्वन्ति धर्णसिम् आदस्य शुष्मिणो रसे विश्वे देवा अमत्सता यदि गोभिर्वसायते निरिणानो विधावति जहच्छर्याणि तान्वा अत्रासै जिघ्रते युजा नप्तिभीर्यो विवस्वतः शुभ्रो न मामृजेयुवा गाः कृण्वानो न निर्णिजम् अतिश्रितिरश्वश्चता गव्या जिगात्यन्व्या वग्नुमीयर्तियं विदे अभिक्षिपक्समग्मतमर्जयन्तीरिषस्पतिं पृष्ठा गृभ्णत वाजिनाः परिदिव्यानि मर्मृषद्विश्वानि सोमपार्थिवा वसूनि याह्यस्मयो एष धिया यात्यण्व्या शूरो रथेभिरा शुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरोधियायते बृहते देवतातये यत्रामृता स आसते एष हितो विनीयतेऽन्तः शुभ्रावतापता यदि तुञ्जन्ति भूर्णयः एष शृङ्गाणि दोधो वच्छिशीते युथ्यो वृषा नृम्णा दधान ओजसा एष रुक्मिभिरीयते वाजी शुभ्रेभिरौचुवेः पतिस्सिन्धूनां भवन् एष वसूनि पिब्दना परुषायैवा अति अवसादेषु गच्छति एतं ब्रूजन्ति मर्जमुपद्रोणेष्वायवाः प्रचक्राणं महीर्षाः एतमुत्यदशक्षिपो मृजन्ति सप्तदितयाः स्वायुधं मदिन्तमं प्रते सोतार ओण्यो रसं मदाय दृश्वये सर्गो न त्यक्ते तशः कृत्वा दक्षस्य रथ्यमपोवसानमन्दसा गोषामण्वेषु सशिमा अनप्तमप्सु दुष्टरौ सोमं पवित्र आसृजा पुनीहीन्द्राय पातवे प्रपूनानस्य चेतसा सोमः पवित्रे अर्षति कृत्वा सदस्थमासदत प्रत्वा नमोभिरिन्दव इन्द्रः सोमासृक्षता महेभराय कारिणाः पुनानो रूपे अव्यये विश्वा अर्षन्नभिश्रियाः शूरो न घोषो तिष्ठति
दिवो न सानोऽपि पीयूषी धारासु तस्य मेधसाः वृथा पवित्रे अर्षति त्वं सोम विपश्चितन्तना पुनानायुषो अव्योवारं विधावसि त्रनिम्नेनेव सिन्धवो घ्नन्तो वृत्राणि पूर्णाया सोमा अश्रुग्रमाशवाः अभिसुवानास इन्दवो वृष्टय पृथिवीमिव इन्द्रं सोमासो अक्षरन्न अत्यूर्मिर्मत्सरो मदः सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयोः आकलशेषु धाविति पवित्रे परिशिच्यते उक्थैर्यज्ञेषु वर्धते अतित्री सोमरोचनारोहन्नभ्राजसे दिवम् इष्णन् सूर्यन्न चोदयः अभिविप्रा अनुशत मूर्धन्यज्ञस्य कारवाः दधानाश्चक्षसि प्रियं तमुत्वा वाजिनन्नरोधिभिर्विप्रावस्य वा मृजन्ति देवतातये मधोर्धारामनुक्षर तीव्रसदस्तमासदः चारुर्ऋताय पीतये परिसुवानो गिरिष्ठा पवित्रे सोमाक्षाः सोमो अक्षाः मदेषु सर्वदा असि त्वं विप्रस्त्वं कविर्मधुप्रजातमन्धसः मदेषु सर्वदा असि तव विश्वे सजोषसो देवासः पीतिमाशता मदेषु सर्वदा असि आयो विश्वानि वार्या वसूनि हस्तयोर्ददे मदेषु सर्वदा असि य इमे रोदसी मही सम्मातरेव दोहते मदेषु सर्वदा असि पर्यो रोदसी उभे सद्यो वाजेभिरर्चति मदेषु सर्वदा असि सशोष्मी कलशेष्वा पुनानो अचिक्रदत मदेषु सर्वदा असि यत्सोमचित्रमुख्यं दिवं पार्थिवं वसु तन्नः पुनानाभरा युवं हिस्तस्वर्पति इन्द्रश्च सोमगोपति ईशानापिप्यतन्धियाः वृषा पुनान आयुषु स्तनयन्नधिबर्हिषि हरिः सन्योनिमासदत अवावशन्तदितयो वृषभस्याधिरेतसि सूनोर्वत्सस्य मातराः कुविद्वृषण्यतीभ्यः पुनानो गर्भमादत आशुक्रन्दुहते पयाः उपशिक्षापतस्तुषो व्यसमाधे शत्रुषु पवमानविदारयिं निशत्रो सोमवृष्ण्यन्निशुष्मन्निव यस्तिरा दूरे वा सतो अन्ति वा प्रकविर्देववीतये व्योवारेभिरर्षति साह्वान् विश्वाभिस्पृधाः सहिष्मा जरितृभ्य आवाजं गोमन्तमिन्वति पवमानः सहस्रिणं परिविश्वानि चेतसामृशसे पवसे मति स नः सोमश्रवो विदः अभ्यर्ष बृहद्यशो मगवद्भ्यो ध्रुवौरैम् ईशं स्तोतृभ्य आभरा त्वं राजेव सुव्रतो गिरः सोमा विवेशिता पुनानो वन्ने अद्भुता स वह्निरप्सु दुष्टरो मृड्यमानो गभस्त्योः सोमश्च मूषु सीदति क्रीडुर्मखो नमो हयुः पवित्रं सोम गच्छसि दधत्स्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्राय मत्सरासः स्वर्विदाः
प्रवृण्वन्तो अभियुजस्सुष्व ये वरिवो विदाः स्वयं स्तोत्रे वयस्कृताः वृथा क्रीडन्त इन्दवसदस्थमभ्येकमित सिन्धोरुर्मा व्यक्षरन् एते विश्वानि वार्या पवमाना शासता हितान् सप्तयो रथे आस्मिन् पिशङ्गमिन्दवो ददाता वेनमादिशे यो अस्मभ्यमराव रुभुर्न रथ्यन्न वन्दधाता केतमादिशे शुक्रापवध्वमर्णसा एत उत्ये अविवशन् काष्ठां वाजिनो अकृता सतः प्रासार्विशुर्मतिम् एते सोमासाशवो रथा इव प्रवाजिनाः सर्गा सृष्टा अहेशता एते वाता इवोरवः पर्जन्यस्यैव वृष्टयाः अग्नेरिव भ्रमावृथा एते पूता विपश्चितः सोमासो दद्याशिरः विपाव्या नशुर्धियाः एते मृष्टा अमर्त्या संसृवासो न शश्रमुः इयक्षन्तः पथोरजाः एते पृष्ठानि रोदसोर्विप्रयन्तो व्यानशुः उतेदमुत्तमौरजाः तन्तुं तन्वानमुत्तममनुप्रवताशता उतेदमुत्यमाय्यम् त्वं सोमपणिभ्य आवसु गव्या निधारयाः तन्तुं तन्तुमचिक्रदः ततन्तन्तुमचिक्रदः सोमा अश्रुग्रमाशवो मधुर्मदस्य धारया अभिविश्वानि काव्या अनुप्रत्नास आयवः पदन्नवीयो अक्रमुः रुचे जनन्त सूर्यम् आपवमाननो भरार्यो अदाशुषो गयम् हृदि प्रजावतीरिषाः अभिसोमास आयवः पवन्ते मद्यं मदम् अभिकोशं मधुश्च्युतं सोमो अर्षति धर्णसिर्दधान इन्द्रयं रसं सुवीरो अभिषस्तिपाः इन्द्राय सोमपवसे देवेभ्यप्सधमाद्याः इन्दो वाजंसि शाससि अस्य पीत्वा मदानामिन्दो वृत्राण्यप्रति जगान जगनच्छनु प्रसोमासो अधन्विषु पवमानास इन्दवः श्रीणाना अप्सु मृञ्जता अभिगावो अधन्विषुरापो न प्रवतायति पुनाना इन्द्रमाशता प्रपवमानधन्वसि सोमेन्द्राय पातवे द्रुभिर्यतो विनीयसे त्वं सोमद्रुमादनः पवस्व चर्षणि सहे सस्निर्यो अनुमाद्याः इन्दो यदद्रिभिः सुतं पवित्रं परिधावसि अरमिन्द्रस्य धाम्ने पवस्ववृत्रहन्तमोक्थेभिरनुमाद्याः शुचिः पावको अद्भुतः शुचिः पावक उच्यते सोमसुतस्य मध्वाः देवावीरघशंसः पवस्वदक्षसाधनो देवेभ्यः पीतये हरे मरुद्भ्यो वायवे मदाः पवमानधिया हितोभियोनिं कनिक्रदत धर्मणा वायुमावीशा स देवैशोभते वृषा कविर्यो न वधिप्रियः वृत्रः देववीतमः विश्वारूपाण्या विशन् पुनानो याति हर्यतः यत्रामृता सासते अरुषो जनयन् गिरः सोमः पवत आयुषक इन्द्रं गच्छन् कविक्रतुः
आपवस्वमदिन्तमपवित्रं धारया कवे अर्कस्य योनिमासदं तममृक्षन्तवाजिनमुपस्थे अदितेरधि विप्रासो अण्व्यार्या तङ्गावो अभ्यनुषत सहस्रधारमक्षितम इन्दुन्धर्तारमादिवः तं वेदां मेधयायन् पवमानमधिद्यवि धर्णसिंभूरिधायसं तमह्यन् भूर्योर्धिया संवसानं विवस्वता पतिं वाचो अदाभ्यम् तौ सानावधिजामयो हरिं हिन्वन्त्यद्रिभिः हर्यन्तं भूरि चक्षसं तन्त्वा हिन्वन्ति वेधसः पवमानगिरावृदम् इन्दविन्द्राय मत्सरम् एष कविरभिष्टुतः पवित्रे अधितोषते पुनानोघ्नन्नपसृधाः एष इन्द्राय वायवे स्वर्जित् परिशिच्यते पवित्रे दक्षसाधनः एष नृभिर्विनीयते दिवो मूर्धा वृषासुतः सोमो वनेषु विश्ववित एष गव्योरचिक्रदत्पवमानो हिरण्ययूः इन्दुः सत्राजिदस्त्रुतः एष सूर्येण हासते पवमानो अदिद्यवि पवित्रे मत्सरो मदाः एष शुष्म्यशिष्यदन्तरिक्षे वृषाहरिः पुनान इन्दुरिन्द्रमा एष वाजिहितो नृभिर्विश्वविन्मनसस्पतिः अव्यो वारं विधावति एष पवित्रे अक्षरत् सोमो देवेभ्यः सुतः विश्वाधामान्यविशन्न एष देवशुभायते धियो नावमर्त्यः वृत्रः देववीतमः एष वृषाकनिक्रदशभिर्जामिभिर्यतः अभिद्रोणानि धावति एष सूर्यमरोचयत् पवमानो विचर्षणिः विश्वाधामानि विश्ववित एष शुष्म्यदाभ्य सोमः पुनानो अर्षति देवावीरघशंसः प्रास्यधारा अक्षरन् वृष्णः सुतस्य उजसा देवां अनुप्रभूषतः सप्तिं मृजन्ति वेधसो गृणन्तः कारवो गिरा ज्योतिर्जज्ञानमुख्यं सुषहा सोमतानि ते पुराणाय प्रभुवसो वर्धा समुद्रमुख्यं विश्वावसूनि संजयन् पवस्व सोमधारया इनुद्वेषांसि सध्रक रक्षासुनो अररुषस्वनात् समस्य कस्यचित् निदो यत्र मुमुच्महे इन्दो पार्थिवं रैन्दिव्यं पवस्वधारया द्युमन्तौ शुष्ममाभरा प्रधारा अस्य शुष्मिणो वृथा पवित्रे अक्षरन्न पुनानो वाचमिष्यति इन्दुर्हियानः सोत्रोभिर्मृज्यमानः कनिक्रदत इयार्तिवग्नुमिन्द्रियम् आनः शुष्मन्दृशायं वीरवन्तं पुरुस्पृहम् पवस्व सोमधारया प्रसोमो अतिधारया पवमानो अशिष्यदत अभिद्रोणान्यासदम् अप्सुत्वा मधुमत्तमं हरिं हिन्वन्त्यद्रिभिः इन्दविन्द्राय पीतये सुनोता मधुमत्तमं सोममिन्द्राय वज्रिणे चारुं शर्धाय मत्सरं प्रसोमासस्वाध्या पवमानासो अक्रमो रयिं कृण्वन्ति चेतनं दिवस्पृथिव्या अधिभवेन्दोद्युम्नवर्धना भवावाजानां पतिः तुभ्यं वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवा सोमवर्धन्ति ते महाः आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यं भवावाजस्य सङ्गते तुभ्यं गावो घृतं पयो बभ्रो दुदुर्हे अक्षितम्
वर्षिष्ठे अधिसानवि स्वायुधस्य ते सतो भुवनस्य पते वयम् इन्दो सखित्वमुष्मसि प्रसोमा सोमदच्युतः श्रवसे नो मघोनाः सुता विदथे अक्रमुः आदीन्त्रितस्य योषणो हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये आदिहंसो यथा गणो विश्वस्याविवशन्मतिम् अत्यो न गोभिरज्यते उभे सोमावचाकशन् मृगो न तक्तो अर्षसि सीदन्द्रतस्य योनिमा अभिगावो अनुशत योषाजारमिव प्रियम् अगन्नाजे यथा हितम् अस्मेधेहि द्युमद्यशो मगवद्भ्यश्च मह्यञ्च सनिमेदामुतश्रवाः प्रसोमासो विपश्चितोपान्नयन्त्युर्मयाः वनानि महिषा इव अभिद्रोणानि बभ्रवः शुक्रारुतस्य धारया वाजङ्गोमन्तमक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्याः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवाः हरिरेति कनिक्रदत अभिब्रह्मीरनुशत यन्निर्तस्य मातराः मर्मृज्यन्ते दिवशिशुं रायः समुद्रांश्चतुरोऽस्मभ्यं सोमविश्वताः आपवस्वसहस्रिणाः प्रसुवानो धारयातनेन्दुर्हिन्वानो अर्षति रुजद्रुडाव्योजसा सुत इन्द्राय वायवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णवे वृषाण वृषभिर्यतं सुन्वन्ति सोममद्रिभिः दुहन्ति शक्मनापयाः भुवत्रितस्य मर्जो भुवदिन्द्राय मत्सरः सौरूपैरज्यते हरिः अभिमृतस्य विष्टपन् दुहते पृश्ने मातरः चारुप्रियतमौ हविः समेन मरुता इमा गिरो अर्षन्ति सश्रुताः धेनुर्वाष्णो अविवशत आनः पवस्वधारया पवमानरयिं पृतुं यया ज्योतिर्विदासीनः इन्दो समुद्रमिङ्खयः पवस्व विश्वमेजया रायो धर्तानोजसा त्वया वीरेण वीरवोभिश्यामपृतन्यतः शराणो अभिवार्यं प्रवाजमिन्दोरिष्यति शिशासन्वाजसा रुचिः व्रताविदान आयुधा तङ्गिर्भिर्वाचमिङ्खयं पुनानं वासयामसि सोमैजनस्य गोपतिं विश्वो यस्य व्रते जनो दाधार धर्मणस्पतेः पुनानस्य प्रभुवसोः असर्जिरथ्यो यथा पवित्रे चम्वो सुतः कार्ष्मन्वाजिन्यक्रमीत सवह्नि सोमजाग्रो विपवस देववीरति अभिकोशं मधुश्च्युतं स नो ज्योतिंषि पूर्व्यपवमानविरोचया क्रत्वे दक्षाय नो हिनु शुम्भमानऋतायुभिर्मृज्यमानो गभस्त्योः पवते वारे अव्यये स विश्वादाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्षा आदिवस्पृष्ठमश्वयुर्गव्ययुः सोमरोऽसि वीरयुः शवसस्पते स सुतपीतये वृषा सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयुः स पवित्रे विचक्षणो हरिरर्षति धर्णसि अभियोनिं कनिक्रदत स वाजिरोचनादिवः पवमानो विधावति रक्षोहावारमव्ययं स त्रितस्यादिसानवि पवमानो अरोचयत जामिभिः सूर्यं सः स वृत्रः वृषा सुतो वरिवो विददाभ्य सोमो वाजमिवासरत स देवः कविनेशितो भेद्रोणानि धावति इन्दुरिन्द्राय मौहना एष उस्य वृषारथो व्योवारेभिरर्षति
गच्छन् वाजं सहस्रिणम् एतन्त्रितस्य योषणो हरिं हिन्वन्त्यद्रिवि इन्दुमिन्द्राय पीतये एतन्त्यौ हरितो दशमर्मृज्यन्ते अपस्वाः याभिर्मदाय शुम्भते एषस्य मानुषी श्वासेनो न विक्षुषीदति गच्छै जारो न योषितम् एषस्य मद्यो रसो वचष्टे दिवशिशुः य इन्दुर्वारमावीशत एषस्य पीतये सुतो हरिर्षति धर्णसे क्रन्दन् योनिमभिप्रियम् आशुरर्ष बृहन्मते परिप्रियेण दाम्ना यत्र देवा इति ब्रवन् परिष्कृण्वन्न निष्कृते जनाय यातयन्निशाः वृष्टिं दिवः परिस्रवा सुत एति पवित्रात् विषिन्दधान ओजसा विचक्षाणो विरोचयन् अयं सयो दिवस परिरघुयामा पवित्रा सिन्धोरुर्मा व्यक्षरत आविवासन् परावतो अतो अर्वावतः सुतः इन्द्राय सृष्ट्रियते मधु समीचीना अनुशत हरिं हिन्वन्त्यद्रिभिः योनावृतस्य सेदता पुनानो अक्रमीदभिविश्वामृधो विचर्षणिः शुम्भन्ति विप्रन्दितिभिः आयोनिमरुणो रोहद्गमदिन्द्रौ वृषासुतः ध्रुवे सदसि सीदति नूनो रैर्महामिन्दोऽस्मभ्यं सोमविश्वताः आपमस्वसहस्रिणं विश्वा सोमपवमानद्युम्नानीन्दवाभरा विदा सहस्रिणीरिषाः सनः पुनान आभर रयं स्तोत्रे सुवीर्यं जरितुर्वर्धया गिराः पुनान इन्दवाभर सोम द्विपरः सौरैं वृषन्निन्दो न उक्थ्यं प्रये गावो न भूर्णयस्त्वेषा अयासो अक्रमो घ्रन्तः कृष्णामपत्वचं सुवीतस्य मनामहेति सेतुन्दुराव्यं संवासो दस्योमव्रतं शृण्वे वृष्टेरिव स्वनः पवमानस्य सुष्मिणाः चरन्ते विद्यतो दिवि आपवस्वमहिमिषं गोमदिन्दो हिरण्यवत अश्वावद्वाजवत्सुतः सपवस्वविचर्षण आमहिरोदसे पृणा उषा सूर्यो न रश्मिभिः परिणश्चर्मयन्त्या धारया सोमविश्वताः सरारसेव विष्टपं जनयन् रोचनादिवो जनयन्नप्सु सूर्यं वसानो गा अपो हरिः एष प्रत्नेन मन्मना देवो देवेभ्यस्परि धारया पवते सुतः वावृधानाय तूर्वये पवन्ते वाजसातये सोमाः सहस्रपाजसः दुहानः प्रत्नमित्पयः पवित्रे परिषिच्यते क्रन्दन् देवा अजिजनत अभिविश्वानिवार्याभिदेवावृता वृधाः सोमः पुनानो अर्षति गोमन्नः सोमवीरवत्श्वावत् वाजवत्सुतः पवस्वबृहतीरिषाः यो अत्य इव मृज्यते गोभिर्मदाय हर्यतः तङ्गिर्भिर्वासयामसि तन्नो विश्वा अवस्यो गिरः शुम्भन्ति पूर्वथा इन्दुमिन्द्राय पीतये पुनानो याति हर्यतः सोमो गिर्भिर्परिष्कृतः विप्रस्य मेध्यातिथेः पवमानो विदारयमस्मभ्यं सोमस्सु श्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो न वाजसृत्कनिक्रन्ति पवित्रा यदक्षारति देवयुः पवस्ववाजसातये विप्रस्य गृणतो वृधे सोमरास्व सुवीर्यं रुचो अक्षरे परमे व्योमन् यस्मिन् देवा अधिविश्वे निषेदो यस्तन्न वेद किं ऋचा करिष्यति य इत्तद्विदुस्त इमे समासते इति पवमानसूक्ते द्वितीयोऽध्यायः। हरि ओम्।